त्मनो यत् पीडया क्रियते तपः परस्योत्सादनार्थं वा तत्तामसमुदाहृतम् आत्मनः यत् पीडया क्रियते तपः

मूढग्राहेणात्मनो यत् मूढग्राहेणात्मनो यत् पीडया क्रियते तपः पीडया क्रियते तपः परस्योत्सादनार्थम् वा परस्योत्सादनार्थं वा परस्योत्सादनार मसमुदाहृतम् तत्तामसमुदाहृतम् मूढग्राहेणात्मनो यत् पीडया क्रियते तपः मूढग्राहेणात्मनो यत् पीडया क्रियते तपः परस्योत्सादनार्थम् वा तत्तामसमुदाहृतम् परस्योत्सादनार्थम् वा तत्तामसमुदाहृतम् मूढग्राहेणात्मनो यत्पीडया क्रियते तपः परस्योत्सादनार्थं वा तत्तामसमुदाहृतम् मूढग्राहेणात्मनो यत्पीडया क्रियते तपः परस्योत्सार्धनार्थम् वा तत्तामसमुदाहृतम्